सर्वेभ्यो नमो नमः। संस्कृत भारती द्वारा समायोजिते अलंकार परिचयस्य अस्मिन् सत्रे अहं ललित पटेलः भवतां सर्वेषां हार्दं स्वागतं करोमि। मित्राणि, अग्रिमेषु सत्रेषु वयम् उपमा अलंकारम्, अनन्वय अलंकारं च पठितवन्तः। अस्मिन् सत्रे वयम् उत्प्रेक्षा अलंकारं पठिष्यामः। मित्राणि, उत्प्रेक्षा अपि उपमावद् सादृश्यमूलकः अलङ्कारः। उपमा, अनन्वयः इत्यत्र साधर्म्यं वाच्यं वर्तते, किन्तु उत्प्रेक्षायां यद् साधर्म्यं वर्तते तद् व्यङ्ग्यं भवति। वाच्य साधर्म्य अलङ्कारान् निरूप्य मम्मटाचार्यः काव्यप्रकाशे व्यंग्य साधर्म्य युक्तम उत्प्रेक्षा अलंकारम निरूपयति। एकेन सामान्येन उदाहरणेन वयम् उत्प्रेक्षाम् अवगच्छामः। मित्राणि, मुखं कमलम् इव सुन्दरम् इत्यत्र उपमा अलंकारः, किन्तु मुखं कमलं मन्ये इत्यत्र उत्प्रेक्षा अलंकारः। मुखं कमलं मन्ये इत्यत्र मुखम् उपमेयम्, कमलम उपमानम, उपमानोपमेययोः अस्मिन् वाक्ये तादात्म्य आधारेण संभावना कृता वर्तते। एतेन कारणेन अत्र उत्प्रेक्षा अलङ्कारः। इयं संभावना अपि सादृश्य आधारेण कृता। अतः मुखमपि सुन्दरं, कमलम् अपि सुन्दरं, द्वयोः एकः साधारण धर्मः। तेन सादृश्येन आधारेण अत्र संभावना क्रियते, कल्पना क्रियते। कविः कल्पनां करोति। मुखं मुखमेव वर्तते, वयं जानीमः, कमलं कमलम् एव, किन्तु मुखं कमलं मन्ये इति कवि मुखस्य कमलत्वेन संभावनां करोति, कल्पनां करोति, तत्र उत्प्रेक्षा अलंकारः भवति। पुनश्च इयं संभावना यद् सादृश्य आधारेण क्रियते, तत्र सादृश्यं यद् वर्तते तद् सादृश्यं व्यङ्ग्यं भवति, न तु वाच्यम्। अत्र या संभावना क्रियते सा संभावना अपि कविकल्पिता, अर्थात आहार्या भवति, न तु वास्तविकी। संक्षेपेण मित्राणि, उत्प्रेक्षायाः चत्वारः अंशाः भवन्ति। एकम्, उपमेयोपमानयोः तादात्म्य आधारेण संभावना क्रियते। द्वितीयं, संभावना कविकल्पिता आहार्या भवति, न तु वास्तविकी। तृतीयः अंशः, इयं संभावना सादृश्य आधारेण क्रियते। एवञ्च चतुर्थः अंशः, इदं साधर्म्यं व्यङ्ग्यं भवति। मित्राणि, यत्र उत्प्रेक्षा भवति तत्र एते चत्वारः अंशाः भवन्ति। के च ते अहं पुनर्वच्मि। यत्र उपमानोपमेययोः तादात्म्य संभावना क्रियते। द्वितीयं, इयं संभावना कविकल्पिता अर्थात आहार्या, न तु वास्तविकी। तृतीयः अंशः, इयं संभावना सादृश्य आधारेण क्रियते। एवञ्च चतुर्थः अंशः, इदं साधर्म्यम् अपि व्यङ्ग्यं भवति, न तु वाच्यम्। मित्राणि, यथा उपमावाचकाः शब्दाः आसन् भवन्ति, तथैव उत्प्रेक्षावाचक शब्दाः अपि वर्तन्ते। के च ते इति प्रश्ने सति उत्तरं वर्तते मन्ये, शङ्के, ध्रुवं, प्रायः, नूनम्, इव इत्यादयः उत्प्रेक्षावाचकाः शब्दाः सन्ति। तदर्थम् एकः श्लोकः अपि अस्ति। मन्ये, शङ्के, ध्रुवं, प्रायो, नूनमित्येवमादयः उत्प्रेक्षावाचकाः शब्दा इव शब्दोऽपि तादृशः।
एते सर्वे अपि शब्दाः उत्प्रेक्षावाचकाः, किन्तु इव शब्द उपमावाचकः उत्प्रेक्षावाचकः। कुत्र उपमावाचकः कुत्र च उत्प्रेक्षावाचकः इति वयम् अन्ते अवगच्छामः, किन्तु एते उत्प्रेक्षायाः अंशाः सन्ति। तर्हि किं लक्षणम् उत्प्रेक्षायाः? अतः मम्मटाचार्येण उत्प्रेक्षायाः लक्षणम् इत्थं कृतं। संभावनम् अथो उत्प्रेक्षा प्रकृतस्य समेन यत् काव्यप्रकाशस्य दशमे उल्लासे उत्प्रेक्षा लक्षणं कुर्वन् मम्मटाचार्य आह संभावनम् अथ उत्प्रेक्षा प्रकृतस्य समेन यत्। इदानीं सूत्रार्थम् अवगच्छामः। अस्य सूत्रस्य कः अर्थः? तर्हि प्रकृतस्य इति लिखितं। प्रकृतस्य इत्यस्य अर्थः भवति उपमेयस्य। समेन अर्थात् उपमानेन सह एकरूपतया अर्थात् तादात्म्य आधारेण यत् संभावनं क्रियते तत्र उत्प्रेक्षा अलङ्कारः भवति। मित्राणि, लक्षणस्य अर्थः तात्पर्यम् इत्थं भवति यत्र प्रकृतस्य अर्थात् उपमेयस्य समेन अर्थात् उपमानेन सह एकरूपतया यत् संभावनं क्रियते तत्र उत्प्रेक्षा अलङ्कारः भवति। यथा मुखं कमलं मन्ये इत्यत्र मुखम् इति उपमेयं, तस्य उपमेयस्य समेन अर्थात् उपमानेन, उपमानं किं वर्तते तत्र कमलम्, अतः कमलेन सह एकरूपतया यद् संभावनं क्रियते तत्र उत्प्रेक्षा अलङ्कारः भवति। पुनः एकः प्रश्नः समुद्भवति, किं नाम संभावनम् इति। तर्हि संभावनं वयम् अवगच्छामः। टीकाकाराः अस्य अर्थं कुर्वन्ति, अतः टीकाकाराः संभावनम् इत्यस्य किम् अर्थं कृतवन्तः इत्यपि वयम् अवगच्छामः। संभावनम् अर्थात् उत्कटकोटिकः सन्देहः। सन्देहः, किन्तु कीदृशः सन्देहः? तर्हि तत्र लिखितं वर्तते उत्कटकोटिकः सन्देहः। उत्कटत्वम् अर्थात् किं? तर्हि उत्कटत्वम् अर्थात् निश्चितप्रायत्वम्। उत्कटैककोटिः संशयः संभावनम्। मित्राणि, प्रकृतस्य अर्थात् उपमेयस्य संशये हि कोटिद्वयं वर्तते। कोटिद्वयम् अर्थात् पक्षद्वयं। संशये पक्षद्वयं वर्तते। यथा एकेन उदाहरणेन वयं स्पष्टीकुर्मः। अयं पुरुषो न वा इत्यत्र एका कोटि, एकः पक्षः पुरुषस्य निषेधः। यस्मिन् संशये कोटिद्वय मध्ये एकस्याः कोटेः अर्थात् एकस्य पक्षस्य उत्कटत्वं निश्चितप्रायत्वं सः एव संशयः संभावनम् उच्यते। एतादृशः संशयः संभावनम् उच्यते। तर्हि किं नाम संभावनम्? तर्हि उत्कटकोटिकः यः संशयः भवति सः संशयः एव संभावनम् उच्यते। अयं पुरुषो न वा इत्यत्र कोटिद्वयं, पुरुषः अस्ति उत न इति कोटिद्वयं, किन्तु एकत्र निषेधः, किन्तु एकत्र भावात्मकः अपि। किन्तु यस्मिन् संशये पक्षद्वय मध्ये अपि एकस्य पक्षस्य उत्कटत्वं निश्चितप्रायत्वं सः एव, तादृशः संशयः एव संभावनम् उच्यते। अतः किं नाम संभावनं? तर्हि तत्र अस्माभिः अवगन्तव्यम् उत्कटकोटिकः यः संशयः वर्तते सः संशयः एव संभावनम् इति वक्तुं शक्यते। मित्राणि, यथा मम्मटस्य लक्षणम् उक्तं तथैव विश्वनाथेन अपि शब्दान्तरेण अन्यत् लक्षणं कृतं वर्तते। तस्य मतानुसारं भवेत् संभावनो उत्प्रेक्षा प्रकृतस्य परात्मना। साहित्यदर्पणस्य 10मे परिच्छेदे इयं लक्षणं वर्तते।
पुनर्वच्मि भवेत् संभावना उत्प्रेक्षा प्रकृतस्य परात्मना। अत्रापि मम्मट लक्षणस्य एव प्रतिबिंबं भवति। यत्र अर्थात काव्ये प्रकृतस्य अर्थात उपमेयस्य परात्मना अर्थात उपमान रूपेण उपमानेन यद संभावना क्रियते तत्र उत्प्रेक्षा नामकः अलङ्कारः भवति। अतः मम्मट लक्षणस्य यः अर्थः सः एव अर्थः अस्य लक्षणस्य। मित्राणि, उत्प्रेक्षायाः भेदाः अपि सन्ति। उत्प्रेक्षायाः बहवः भेदाः विश्वनाथेन साहित्यदर्पणे निरूपिताः सन्ति, किन्तु मुख्यभेदाः के इति वयम् अवलोकयामः। तर्हि मित्राणि, उत्प्रेक्षायाः मुख्यत्वेन भेदद्वयम्। एकं वाच्योत्प्रेक्षा, अपरं च प्रतीयमानोत्प्रेक्षा। एवं उत्प्रेक्षा द्विधा भवति, वाच्या उत्प्रेक्षा, प्रतीयमाना उत्प्रेक्षा इति। मित्राणि, किं नाम वाच्योत्प्रेक्षा, किं नाम च प्रतीयमानोत्प्रेक्षा, तर्हि तदपि अवगच्छामः। यत्र ध्रुवं, प्रायः, नूनं, मन्ये, शङ्के, अवैमि, ऊहे, तर्कयामि, जाने, उत्प्रेक्षे इत्यादिभिः प्रतिपादकैः सहिता उत्प्रेक्षा सामग्री वर्तते, तत्र वाच्या उत्प्रेक्षा भवति। किन्तु यत्र प्रतिपादक शब्द रहिता उत्प्रेक्षा सामग्री वर्तते तत्र प्रतीयमानोत्प्रेक्षा अर्थात व्यंग्या उत्प्रेक्षा भवति। एवं द्वयोः मध्ये भेदः। मित्राणि, पुनः वच्मि, यत्र उपमा प्रतिपादक शब्द सहित उत्प्रेक्षा सामग्री वर्तते तत्र वाच्योत्प्रेक्षा। यत्र उत्प्रेक्षा सामग्री रहित उत्प्रेक्षा वाचक शब्द रहित सामग्री वर्तते, उत्प्रेक्षा सामग्री वर्तते, तत्र प्रतीयमाना उत्प्रेक्षा भवति। उभयोरपि प्रकारयोः उत्प्रेक्षयोः उत्प्रेक्षं यत् तद् चतुष्प्रकारकं भवति। एतद्द्वयोः प्रकारयोः अपि चत्वारः पुनः भेदाः भवन्ति। के च ते? तर्हि जातिः, गुणः, क्रिया, द्रव्यम् इति चतुर्णाम् अपि भेदात् अर्थात जातेः, गुणस्य, क्रियायाः, द्रव्यस्य च भेदात् चतुर्विधम् उत्प्रेक्षम् अपि पुनः अग्रे षोडशविधं भवति। अतः जाति वाच्योत्प्रेक्षा, तथैव गुणवाच्योत्प्रेक्षा, क्रियावाच्योत्प्रेक्षा, द्रव्यवाच्योत्प्रेक्षा, तथैव चत्वारः भेदाः प्रतीयमानोत्प्रेक्षायाः। एवं प्रत्येकम् उत्प्रेक्षायाः चातुर्विध्यं भवति। तेषां चतुर्विधानाम् अपि पुनः अष्टौ प्रकाराः भवन्ति। एवं आहत्य अष्टप्रकारका अपि जाति, गुण, द्रव्याणाम् अष्टप्रकाराणाम् अपि भावाभिमान अभावाभिमानयोः भेदात् एकत्र भावाभिमानम् अन्यत्र अभावाभिमानम् इति भेदद्वयम्, अष्टप्रकाराणाम् अपि भेदद्वयं भवति। एवं षोडश भेदवती उत्प्रेक्षा संपद्यते। अतः षोडश भेदाः एवं भवन्ति। पुनः वच्मि, वाच्योत्प्रेक्षा तेषामपि चातुर्विध्यम्, एवं च प्रतीयमानोत्प्रेक्षा तेषामपि चातुर्विध्यम्, आहत्य अष्टप्रकारका उत्प्रेक्षा तेषाम् अपि पुनः अष्टप्रकाराणाम् अपि भावाभिमानेन अभावाभिमानेन द्वैविध्यं भवति। अतः षोडश प्रकाराः सम्पद्यन्ते। तेषां षोडश भेदानाम् अपि उत्प्रेक्षणस्य गुणक्रिययोः निमित्तयोः भेदात् 32 भेदाः भवन्ति। एवं अग्रे पुनः भेदाः भवन्ति चेत्
अष्टाशीतिः भेदाः विश्वनाथेन प्रोक्ताः। सर्वेषामपि भेदानां वर्णनं वयम् अत्र न करिष्यामः, किन्तु मम्मटाचार्येण अपि भेदाः न प्रदर्शिताः, किन्तु अलङ्कारिकाणां मतानुसारं मुख्यरूपेण उत्प्रेक्षा त्रिधा भवति, हेतु फल स्वरूप भेदात्। अतः हेतुत्प्रेक्षा, फलोत्प्रेक्षा एवंच स्वरूपोत्प्रेक्षा एवं त्रिविधा उत्प्रेक्षा भवति। वयं त्रयाणाम् अपि उदाहरणेन सहितं तात्पर्यम् अवगच्छामः। तर्हि तदर्थं उदाहरणत्रयं वयं क्रमेण अवलोकयिष्यामः। तत्र प्रथमम् उदाहरणं हेतुत्प्रेक्षा, तस्य एकम् उदाहरणम् अत्र प्रस्तूयते। मम्मटाचार्येण काव्यप्रकाशे इदम् उदाहरणं प्रोक्तं वर्तते। अहम् उदाहरणं वच्मि, भवन्तः ध्यानेन पश्यन्तु। उन्मेषं यो मम न सहते जातवैरी निशायाम्, इंदोर इंदिवर दलदृशा तस्य सौंदर्य दर्पः, नीतः शांतिं प्रसभम् अनया वक्त्रकान्तेति हर्षात्, लग्ना मन्ये ललिततनु ते पादयोः पद्मलक्ष्मीः इति। तस्य पदच्छेदं कुर्मः। उन्मेषं यो यः मम न सहते जातवैरी निशायाम्, इंदोः इंदिवर दलदृशा तस्य सौंदर्यदर्पः, नीतः शांतिं प्रसभम् अनया वक्त्रकान्त्या इति हर्षात्, लग्ना मन्ये ललिततनु ते पादयोः पद्मलक्ष्मीः इति। मित्राणि, अस्य श्लोकस्य अर्थमपि वयम् अवगच्छामः। अर्थालङ्कारः पुनः उत्प्रेक्षातु। अत्र अस्मिन् पद्ये नायकस्य नायिकां प्रति चाटुः उक्तिः इयं। तावद् आगच्छन्तु, तस्यार्थम् अवगच्छामः। अहं क्रमेण शब्दार्थं वच्मि। मित्राणि, अत्र शान्तिं नीतः इति मुख्यांशः वर्तते। नीतः अर्थात् प्रापितः, शान्तिं नीतः शान्तिं प्रापितः इति अर्थः। तर्हि तत्र प्रश्नः सम् उद्भवति, शान्तिं नीतः, नीतः अर्थात् कः नीतः? तर्हि लावण्यगर्वः, सौन्दर्यदर्पः। चन्द्रस्य यः सौन्दर्यदर्पः अस्ति, सः सौन्दर्यदर्पः अनया नायिकया शान्तिं नीतः अर्थात् शान्तिं प्रापितः, दूरीकृतः इति। चन्द्रस्य यः सौन्दर्यगर्वः वर्तते, लावण्यगर्वः वर्तते, सः गर्वः अनया सुन्दर्या नायिकया सः गर्वः दूरीकृतः इति अस्य श्लोकस्य भावार्थः। किन्तु वयं शब्दशः अर्थम् अवगच्छामः। यः जातवैरी अर्थात् सहज शत्रु, निशायाम् अर्थात् रात्रौ, मम पद्मलक्ष्म्याः उन्मेषं न सहते अर्थात् विकासं न सहते। जातवैरी यः सहज शत्रुः वर्तते, अत्र चन्द्रस्य कृते इदम् उक्तं वर्तते, यः मम सहज शत्रुः निशायां रात्रौ मम पद्मलक्ष्म्याः विकासं न सहते, उन्मेषं न सहते, तस्य चन्द्रस्य इंदोः अर्थात् चन्द्रस्य, तस्य चन्द्रस्य सौन्दर्यदर्पः, लावण्यगर्वः, लावण्याभिमानम् इति। इंदिवरदलदृशा अनया नायिकया इत्यस्य विशेषणं वर्तते। सा नायिका कीदृशी? इंदिवरदल दृष्टिः नायिका। इंदिवर अर्थात् नीलकमलं, तस्य दले अर्थात् पत्रे
तस्य पर्णे पत्रे इव दृशौ, दृशौ अर्थात चक्षुषी यस्याः सा तथा भूता नायिका वर्तते। तथा भूतया अर्थात इंदिवर दल दृशा नायिकया अनया अर्थात सुंदरिया वक्त्रकांत्या अर्थात मुखदीप्त्या, वक्त्रस्य कांत्या मुखस्य दीप्त्या नायिकाया मुखम कांतियुक्तं वर्तते। तया कांत्या मुखस्य कांत्या वक्त्रकांत्या प्रसभम अर्थात बलात्, करणम यथा स्यात् तथा अर्थात बलपूर्वकम बलात्, शांतिं नीतः अर्थात दूरीकृतः, लावण्य गर्वः दूरीकृतः। अतः नायकः नायिकां प्रति वदति, हे ललित तनु अर्थात हे सुंदर शरीरे, पद्म लक्ष्म्याः पद्मलक्ष्मी अर्थात कमल शोभा, हर्षात आनंदात, ते अर्थात तव अर्थात नायिकायाः पादयोः चरणयोः लग्ना सक्ता इति मन्ये, इति अहं मन्ये, मन्ये अर्थात तर्कयामि। नायकः वदति इदानीं या पद्मशोभा कमलशोभा तव चरणयोः पतिता लग्ना इति अहं मन्ये, इति अहं तर्कयामि विचारयामि इति। एवं मित्राणि अत्र कथम उत्प्रेक्षा अलंकारः भवति अस्मिन् श्लोके इति वयं पश्यामः। अत्र उपमेयभूता पादशोभा वर्तते, उपमानभूता या वर्तते पद्मत्वशोभा। उपमेयभूता तु नायिकायाः पादशोभा, किन्तु उपमानभूता वर्तते पद्मशोभा। अत्र उपमेयभूता या पादशोभा उपमानभूत हर्ष हेतुक पद्मशोभात्वेन संभाविता। अतः अत्र हेतुत्प्रेक्षा। अत्र पद्मलक्ष्म्याः कामिनी चरणयोः स्वभाव लग्नत्वं हर्ष हेतुक लग्नत्वं तादात्म्येन संभावितम्। अतः अत्र उत्प्रेक्षा अलंकारः भवति। पुनः अत्र हेतुत्प्रेक्षा अलंकारः। अत्र हर्ष हेतुक लग्नत्वं तादात्म्यम् अत्र संभावितं वर्तते। मित्राणि वयं जानीमः पादस्य यद् लालित्यं भवति, यद् रक्तत्वं भवति, पादयोः यद् रक्तत्वं तत्तु उपमेयभूतं वर्तते, किन्तु यद् पद्मस्य रत्नत्वं भवति, रक्तत्वं भवति तत्तु उपमानभूतम्। अत्र द्वयोः उपमान उपमेययोः सादृश्य आधारेण एका कल्पना संभावना कृता वर्तते। अतः अत्र उत्प्रेक्षा अलंकारः। अतः अत्र उत्प्रेक्षा अलंकारः पुनः हेतुभूता अर्थात हेतुत्प्रेक्षा अत्र वक्तुं शक्यते। एवं एकम् उदाहरणम् अस्माभिः अवलोकितम्। अपरम् एकम् उदाहरणं पश्यामः मित्राणि। यद् उदाहरणम् अस्माभिः अवलोकितं तत्र उपमा प्रति उत्प्रेक्षा प्रति प्रतिपादक शब्दानाम् उल्लेखः न वर्तते। अतः अत्र वाच्योत्प्रेक्षा इति वक्तुं शक्नुमः। क्षम्यताम्, अत्र मन्ये इति लिखितम्, अतः वाच्योत्प्रेक्षा इति वयं वक्तुं शक्नुमः। किन्तु यत्र उत्प्रेक्षा प्रतिपादक शब्दानाम् उल्लेखः न भवति तत्र प्रतीयमानोत्प्रेक्षा इति वक्तुं शक्नुमः। अतः वाच्योत्प्रेक्षा तत्रापि हेतुत्प्रेक्षा अत्र अस्मिन् उदाहरणे वर्तते। इदानीं द्वितीयम् एकम् उदाहरणं पश्यामः। इदं तु प्रसिद्धम् उदाहरणं। मृच्छकटिकस्य अयं श्लोकः। लिम्पतीव तमो अंगानि वर्षतीव अंजनं नभः असत्पुरुष सेवेव दृष्टिर्विफलतां गता। अहं पदच्छेदं करोमि, अनन्तरं तस्य भावार्थम् अवगच्छामः। लिम्पति इव तमः अंगानि वर्षति इव अंजनं नभः असत्पुरुष सेवा इव दृष्टिः विफलतां गता इति। शूद्रक कवि कृते
मृच्छकटिक नाम्नी प्रकरणे प्रथमे अंके इदं पद्यं वर्तते। तत्र गाढ अंधकार वर्णनं वर्तते। तमः अर्थात अंधकारः अंगानि अवयवान् लिम्पति इव। अंधकारः अंगानि लिम्पति इव। द्वितीयं चरणमस्ति नभः अर्थात आकाशः अंजनं कज्जलं वर्षति इव। अतः दृष्टि नेत्रम् असत्पुरुषस्य दुर्जनस्य सेवा इव विफलतां व्यर्थतां गता प्राप्ता इति अर्थः। मित्राणि, अंधकारः यथा अंगान् अवयवान् लिम्पति, नभः अर्थात आकाशः कज्जलं वर्षति, तथैव नेत्रं दृष्टिः असत्पुरुष सेवा इव दुर्जनस्य सेवा इव विफलतां प्राप्ता इति अस्य श्लोकस्य भावार्थः। श्लोके अस्मिन् उपमेयभूतं यद् व्यापनम् एवञ्च तस्य उपमानभूतं लेपनरूपतया संभावना कृता वर्तते। तथा च उपमेयभूतं यद् नभकर्तुक अंजन कर्म वर्तते तस्य उपमानभूतं वर्षणरूपतया संभावना कृता। अतः उपमेयभूतं व्यापनं लेपनरूपतया संभावितम् एवञ्च उपमेयभूतं यद् नभकर्तुक अंजन कर्म वर्तते तद उपमानभूतं वर्षणरूपतया संभावितम्। अतः अत्र उत्प्रेक्षा वर्तते, किन्तु अत्र स्वरूपोत्प्रेक्षा वर्णनं क्रियते कस्यचित् पदार्थस्य। अतः अत्र पुनः तत्रापि क्रिया वर्तते, जाति गुण क्रिया द्रव्य, अत्र क्रिया वर्तते। अतः क्रिया स्वरूपोत्प्रेक्षायाः इदम् उदाहरणं वर्तते। एवं अस्माभिः द्वितीयम् उदाहरणम् अपि अवलोकितम्। इदानीं तृतीयम् एकम् अन्तिमम् उदाहरणं वयम् अवलोकयामः। एतत्तु विश्वनाथेन साहित्यदर्पणे प्रदत्तम् उदाहरणं वर्तते। रघुवंशस्य पद्यमिदं। ज्ञाने मौनं क्षमाशक्तौ त्यागे श्लाघा विपर्ययः गुणा गुणानुबन्धित्वात् तस्य सप्रसवा इव। प्रसिद्धः श्लोकः। तस्यार्थं तावद् अवगच्छामः। तस्य राज्ञः दिलीपस्य अत्र के गुणाः सन्ति तेषां गुणानां वर्णनम् अस्मिन् श्लोके कालिदासेन कृतमस्ति। अत्र पश्यतु, दिलीपस्य ज्ञाने सत्यपि मौनम् अर्थात तूष्णीं भावावलंबनम् इति गुणः। शक्तौ अर्थात सामर्थ्ये सत्यपि क्षमा वर्तते। सामर्थ्यम् अस्ति सामर्थ्ये सति क्षमा। एवं ज्ञाने सति मौनम्, त्यागे सति दान कृते, त्यागे अर्थात दान कृते अपि श्लाघा विपर्ययः। स्वस्य प्रशंसां न करोति, दानं करोति तथापि। अतः आत्म प्रशंसा पराङ्गमुक्ता वर्तते गुणः। दान कृते अपि अयं गुणः। अनेन प्रकारेण अत्र राज्ञः दिलीपस्य शौर्यादयः क्षम्यतां सद्गुणाः ये मौनादयः सन्ति। यथा मौनं, यथा क्षमा, यथा श्लाघा विपर्ययः, एते सद्गुणाः सन्ति। तेषां गुणानुबन्धित्वात् अर्थात तेषां गुणानाम् अनुयायित्वात् प्रसवः इव सह प्रसवः ये गुणाः सन्ति तादृशः तथा भूताः अर्थात सहोदराः इव आसन्। दिलीपे एते गुणाः कथम् आसन् तर्हि कालिदासः अत्र कथयति एते गुणाः मौनादयः एते गुणाः आसन्। ते गुणाः गुणानुबन्धित्वात् अनुयायित्वात् प्रसवाः इव आसन्। प्रसवाः अर्थात सहोदराः सहजन्मानः इव आसन्। एवं श्लोके अस्मिन् राज्ञः दिलीपस्य गुणानां संभावना सहोदरा इव कृता वर्तते। अतः अस्मिन् उदाहरणे अपि
उत्प्रेक्षा अलङ्कारः अत्रापि इव इति उत्प्रेक्षा वाचक शब्दस्य उल्लेखः वर्तते, अतः वाच्योत्प्रेक्षा। पुनः अत्र गुणानां कथनं कृतं वर्तते, अतः गुणोत्प्रेक्षा इति वक्तुं शक्नुमः। अग्रिमे उदाहरणे यथा क्रियोत्प्रेक्षा आसीत् तथैव अस्मिन् उदाहरणे गुणोत्प्रेक्षा, अतः इदं वाच्य गुणोत्प्रेक्षायाः उदाहरणम् इति वक्तुं शक्नुमः। मित्राणि, मुख्यरूपेण त्रयः भेदाः, एक हेतुत्प्रेक्षा, द्वितीयं च फलोत्प्रेक्षा, तृतीयं च स्वरूपोत्प्रेक्षा। एवं मुख्यरूपेण अलङ्कारिकाः गुणत्रयम् एव स्वीकुर्वन्ति, किन्तु विश्वनाथः अष्टाशीति भेदान् सोदाहरणं विवेचयति। सर्वेषां भेदानाम् अत्र उल्लेखः मया न क्रियते। मित्राणि, इदानीं प्रश्नः समुद्भवति, कः भेदः उपमा उत्प्रेक्षयोः? महत्वपूर्णः अंशः। तर्हि वयं भेदविषये इदानीं चिन्तनं कुर्मः। मित्राणि, द्वापि सादृश्यमूलकौ अलङ्कारौ, तथापि तयोः परस्परं भेदः वर्तते। तद्यथा अत्र एकः अंशः, इव, यथा, वा, समं, तुल्यम् इत्यादयः उपमावाचक शब्दाः यत्र भवन्ति तत्र उपमा अलङ्कारः इति तु स्पष्टमेव। तथैव मन्ये, शङ्के, ध्रुवं, प्रायः, नूनम् इत्यादयः शब्दाः यत्र वर्तन्ते तत्रापि स्पष्टरूपेण उत्प्रेक्षा बोध्यम्। द्वितीयः अंशः, उपमायां सादृश्यं वाच्यं भवति, उत्प्रेक्षायां सादृश्यं व्यङ्ग्यं भवति इति द्वितीयः भेदः। तृतीयः भेदः, उपमायां द्वयोः पदार्थयोः साधर्म्य आधारेण सादृश्यं वर्तते, उत्प्रेक्षायां द्वयोः पदार्थयोः तादात्म्य आधारेण संभावना वर्तते। पुनः इयं संभावना अपि अलौकिकी संभावना, आहार्य अर्थात वास्तविकी न। अयमपि महत्वपूर्णः भेदः। मित्राणि, अवगच्छन्तु, उपमायां द्वयोः पदार्थयोः साधर्म्य आधारेण सादृश्यं वर्तते, उत्प्रेक्षायाम् अपि सादृश्यं तु वर्तते, किन्तु साधर्म्य आधारेण, तादात्म्य आधारेण तत्र संभावना क्रियते। पुनः इयं संभावना अपि अलौकिकी न तु लौकिकी, अर्थात वास्तविकी न भवति संभावना, किन्तु आहार्य संभावना, कविकल्पिता संभावना भवति इति। इदानीं महत्वपूर्णः अंशः भवति, इव शब्द उपमायाः अपि वाचकः, उत्प्रेक्षायाः अपि वाचकः, अतः द्वयोः वाचकः इव शब्दः भवति। किन्तु कुत्र उत्प्रेक्षा, कुत्र उपमा, इव शब्दस्य प्रयोगः तु उपमायाम् अपि भवति, उत्प्रेक्षायाम् अपि भवति, किन्तु उत्प्रेक्षायाम् इव शब्दस्य प्रयोगः प्रायेण क्रियापदेन सह भवति। यथा लिम्पति इव, पश्यतु अत्र लिम्पति इति क्रियापदं, क्रियापदेन सह लिम्पति इव, वर्षति इव, अत्र क्रियापदेन सह यत्र इव शब्दस्य प्रयोगः भवति तत्र मित्राणि निश्चयेन उत्प्रेक्षा अलङ्कारः एव भवति। अतः अस्माभिः अवगन्तव्यम्, इव शब्दस्य प्रयोगः यत्र क्रियापदेन सह भवति तत्र निस्संशयम् उत्प्रेक्षा अलङ्कारः एव। किन्तु यत्र इव शब्दस्य प्रयोगः क्रियया सह न भवति तत्र अस्माभिः चिन्त्यं भवति, तत्र उत्प्रेक्षा वा उपमा। तर्हि तत्र उत्प्रेक्षायाः निर्णयः अस्माभिः लक्षणस्य आधारेण करणीयः। उपमायाः प्राणः सादृश्यं वर्तते, उत्प्रेक्षायाः प्राणः संभावना। सादृश्यस्थले उपमानार्थस्य वास्तविकी सत्ता भवति। यथा मुखं कमलम् इव सुन्दरं, तत्र मुखस्य अपि वास्तविकी सत्ता, कमलस्य अपि वास्तविकी सत्ता। एवं उपमानार्थस्य यथा कमलस्य अर्थात उपमानस्य यः अर्थः भवति तस्य अपि वास्तविकी सत्ता वर्तते, किन्तु संभावना यत्र क्रियते तत्र संभावना स्थले उपमानं कविकल्पितं वर्तते। एवं प्रकारेण
उपमेयभूत पदार्थस्य उपमानभूत सत्पदार्थेन सह सादृश्य संबंधात् उपमालंकारः। किंतु उपमेयभूत पदार्थस्य कल्पित उपमानभूत असत् पदार्थेन सह संभावना क्रियते तत्र उत्प्रेक्षा। अयं महत्वपूर्णः अंशः। मित्राणि, अस्माभिः एतद् अवगन्तव्यम्, एतद् पुनः अपि अहं वच्मि। संभावना स्थले उपमानं कविकल्पितं भवति, एवञ्च सादृश्य स्थले उपमानं कविकल्पितं न भवति। यत्र उपमेयभूतं पदार्थस्य उपमानभूत सत्पदार्थेन सह सादृश्यं वर्तते तत्र उपमा, किंतु यत्र उपमेयभूत पदार्थस्य कल्पित उपमानभूत असत् पदार्थेन सह संभावना क्रियते तत्र उत्प्रेक्षा। एवं उपमा उत्प्रेक्षयोः भेदः अस्माभिः अवगन्तव्यः। मित्राणि, अत्र उत्प्रेक्षा अलङ्कारस्य विवेचनं समाप्तं भवति। अग्रे वयम् अग्रिमे सत्रे पुनः अलङ्कार परिचयं करिष्यामः। धन्यवादः। सर्वेभ्यो नमो नमः।